शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। हरे रामेति कृष्णेति नाम संकीर्तनं सदा लोकक्षेमाय कुर्वन्तं प्रेमिकं सद्गुरुं भजे। देवदेव जगन्नाथा पुण्यश्रवणकीर्तना सप्ताहश्रवणं देवा सफलं कुरु सर्वदा। मनोरथो मदीयोऽयं सफलः सर्वदा त्वया निर्विघ्नेनैव कर्तव्यः दासोऽहं तव केशव। शुकरूपप्रबोधज्ञा सर्वशास्त्रविशारदा एतत्कथाप्रकाशेन मदज्ञानं विनाशय। भवे भवे यदा भक्तिः पादयो तव जायते तदा कुरुष्व देवेश नाथस्त्वं नो यतः प्रभुः। नाम संकीर्तनं यस्य सर्वपापप्रणाशनं प्रणामो दुःखशमनः तं नमामि हरिं परम्। संसारसागरं मग्ने दीनं मां करुणानिधे कर्मग्राहगृहीताङ्गं मामुद्धर भवार्णवात्। श्रीमद्भागवताख्योऽयं प्रत्यक्षकृष्ण एव हि स्वीकृतोऽसि मया नाथ मुक्त्यर्थं भवसागरे। जन्माद्यस्य यतोऽन्वयादितरतश्च अर्थेषु अभिज्ञस्वराट् तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यत्सूरयः। तेजो वारिमृदां यथा विनिमयो यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि। कस्मै येन विभासितोऽयमतुलं ज्ञानप्रदीपः पुरा तद्रूपेण च नारदाय मुनये कृष्णाय तद्रूपिणा। योगीन्द्राय तदात्मनाथ भगवद्राताय कारुण्यतः तच्छुद्धं विमलं विशोकममृतं सत्यं परं धीमहि। धर्मः प्रोज्झितकैतवोऽत्र परमो निर्मत्सराणां सतां वेद्यं वास्तवमत्र वस्तु शिवदं तापत्रयोन्मूलनम्। श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यतेऽत्र कृतिभिः शुश्रूषुभिस्तत्क्षणात्। निगमकल्पतरोर्गलितं फलं शुकमुखादमृतद्रवसंयुतं पिबत भागवतं रसमालयं मुहुरहो रसिका भुवि भावुकाः। यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरहकातर आजुहाव पुत्रेति तन्मयतया तरवोऽभिनेदुः तं सर्वभूतहृदयं मुनिमानतोऽस्मि। यस्वानुभावमखिलश्रुतिसारमेकम् अध्यात्मदीपम् अतितितीर्षतां तमोऽन्धम् संसारिणां करुणयाः पुराणगुह्यं तं व्याससूनुमुपयामि गुरुं मुनीनां। सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रयविनाशाय श्रीकृष्णाय वयं नुमः। कृष्णाय वासुदेवाय
देवकी नन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। नमः पङ्कजनाभाय नमः पङ्कजमालिने नमः पङ्कजनेत्राय नमस्ते पङ्कजाङ्घ्रये। पीताम्बरं करविराजितशङ्खचक्र कौमोदकीं सरसिजं करुणासमुद्रं राधासहायम् अतिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि। सत्यव्रतं सत्यपरं त्रिसत्यं सत्यस्य योनिं निहितं च सत्ये सत्यस्य सत्यं ऋतसत्यनेत्रं सत्यात्मकं त्वां शरणं प्रपन्नाः। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द। अथ श्रीमद्भागवते षष्ठस्कन्धे अष्टमोऽध्यायः। राजा उवाच यया गुप्तः सहस्राक्षः सवाहान् रिपुसैनिकान् क्रीडन् इव विनिर्जित्य त्रिलोक्या बुभुजे श्रियं भगवन् तत् मम आख्याहि वर्म नारायण आत्मकं यथा आततायिनः शत्रून् येन कुप्तः अजयन् मृधे। श्रीशुक उवाच वृतः पुरोहितः त्वाष्ट्रः महेन्द्राय अनुपृच्छते नारायणाख्यं वर्म अह तद् इह एकमनाः शृणु। विश्वरूप उवाच धौत अङ्घ्रिपाणिः आचम्य सपवित्र उदङ्मुखः कृतस्वाङ्गकरन्यासः मन्त्राभ्यां वाग्यतः शुचिः नारायणमयं वर्म सन्नह्येद् भय आगते पादयोः जानुनोः उर्वोः उदरे हृदि अथ उरसि मुखे शिरस्य अनुपूर्व्याद् ओङ्कारादीनि विन्यसेत्। ॐ नमो नारायणाय इति विपर्ययम् अथ अपि वा करन्यासं ततः कुर्याद् 12 अक्षरविद्यया प्रणवादि अकारान्तम् अङ्गुली अङ्गुष्ठपर्वसु न्यसेद् हृदय ओङ्कारं विकारम् अनुमूर्धनि षकारं तु भ्रुवः मध्ये णकारं शिखया दिशेत् वेकारं नेत्रयोः युञ्ज्यात् नकारं सर्वसन्धिषु मकारम् अस्त्रम् उद्दिश्य मन्त्रमूर्तिः भवेद् बुधः सविसर्गं फडन्तं तत् सर्वदिक्षु विनिर्दिशेत्। ॐ विष्णवे नमः इति आत्मानं परमं ध्यायेद् ध्येयं षड् शक्तिभिः युतं विद्या तेजः तपो मूर्तिम् इमं मन्त्रम् उदाहरेत्। ॐ हरिः विदध्यात् मम सर्वरक्षां न्यस्त अङ्घ्रि पद्मः पतकेन्द्रपृष्ठे
दर अरि चर्म असि गदेषु चाप पाशान् दधानः अष्टगुणः अष्टबाहुः जलेषु मां रक्षतु मत्स्यमूर्तिः यादो गणेभ्यः वरुणस्य पाशात् स्थलेषु माया वटुवामनः अव्यात् त्रिविक्रमः खे अवतु विश्वरूपः दुर्गेषु अटवी आजि मुखादिषु प्रभुः पायात् नृसिंहः असुरयूथपारिः विमुञ्चतः यस्य महा अट्टहासं दिशः विनेदुः न्यपतन् च गर्भाः रक्षतु असौ माध्वनि यज्ञकल्पः स्वधंश्रयोः उन्नीतधरः वराहः रामः अद्रिकूटेषु अथ विप्रवासे सलक्ष्मणः अव्याद् भरत अग्रजः अस्मान् माम् उग्रधर्माद् अखिलात् प्रमादात् नारायणः पातु नरश्च हासात् दत्तः तु अयोगाद् अथ योगनाथः पायाद् गुणेशः कपिलः कर्मबन्धात् सनत्कुमारः अवतु कामदेवात् हयशीर्षा मां पथि देवहेळनात् देवर्षिवर्यः पुरुष अर्चन अन्तरात् कूर्मः हरिः मां निरयाद् अशेषात् धन्वन्तरिः भगवान् पातु अपथ्याद् द्वन्द्वाद् भयाद् ऋषभः निर्जितात्मा यज्ञः च लोकाद् अवताद् अजनान्ताद् बलः गणात् क्रोधवशाद् अहीन्द्रः द्वैपायनः भगवान् अप्रबोधाद् बुद्धस्तु भाकण्ठगणात् प्रमादात् कल्किः कलेः कालमलात् प्रपातु धर्मावनाय उरुकृत अवतारः मां केशवः गदया प्रातः अव्याद् गोविन्द आसङ्गवम् आत्तवेणुः नारायणः प्राण उदातशक्तिः मध्यन्दिने विष्णुः हरि इन्द्रपाणिः देवः अपराह्ने मधुः उग्रधन्वा सायं त्रिधामावतु माधवः मां दोषे हृषीकेश उतार्धरात्रे निशीथ एकः अवतु पद्मनाभः श्रीवत्सधाम अपररात्र ईशः प्रत्यूष ईशः असिधरः जनार्दनः दामोदरः अव्याद् अनुसन्ध्यं प्रभाते विश्वेश्वरः भगवान् कालमूर्तिः चक्रं युगान्त अनल तिग्मनेमि भ्रमत् समन्ताद् भगवत्प्रयुक्तं दन्दग्धि दन्दग्धि अरिसैन्यमाशु कक्षं यथा वातसखो हुताशः गदे अशनि स्पर्शन विस्फुलिङ्गे निष्पिण्ढि निष्पिण्ढि अजित प्रियासि कूष्माण्ड वैनायक यक्षरक्षः भूत अग्रहान् चूर्णय चूर्णय अरीन् त्वं यातुधान प्रमथ प्रेत मातृपिशाच विप्रग्रह घोर दृष्टीन् दरेन्द्र विद्रावय कृष्ण पूरितः भीमस्वनः अरेः हृदयानि कम्पयन् त्वं तिग्मधारा असिवर अरिसैन्यं
ईशप्रयुक्तः मम छिन्धि छिन्धि चक्षूंषि चर्मन् शतचन्द्र छादय दुषामघोनां हर पापचक्षुषां यन्नः भयं ग्रहेभ्यः अभूत् केतुभ्यः नृभ्य एव च सरीसृपेभ्यः दंष्ट्रिभ्यः भूतेभ्यः अम्भोभ्य एव वा सर्वाणि एतानि भगवन् नामरूप अस्त्रकीर्तनात् प्रयान्तु संक्षयं सद्यः ये नः श्रेयः प्रतीपकाः गरुडः भगवान् स्तोभः छन्दोमयः प्रभुः रक्षतु अशेष कृच्छ्रेभ्यः विश्वक्सेनः स्वनामभिः सर्व आपद्भ्यः हरेः नामरूप यान आयुधानि नः बुद्धि इन्द्रिय मनः प्राणान् पान्तु पार्षदभूषणाः यथा हि भगवान् एव वस्तुतः सद् असद् च यत् सत्येन अनेन नः सर्वे यान्तु नाशम् उपद्रवाः यथा ऐकात्म्य अनुभावानां विकल्परहितः स्वयं भूषण आयुध लिङ्गाख्य धत्ते शक्तिः स्वमायया तेन एव सत्यमानेन सर्वज्ञः भगवान् हरिः पातु सर्वैः स्वरूपैः नः सदा सर्वत्र सर्वगः विदिक्षु दिक्षुः ऊर्ध्वम् अधः समन्तात् अन्तर्बहिः भगवान् नारसिंहः प्रहापयन् लोकभयं स्वनेन स्वतेजसा ग्रस्त समस्ततेजाः मघवन् इदम् आख्यातं वर्म नारायण आत्मकम् विजेष्यसि अञ्जसा येन दंशितः असुरयूथपान् एतद् धारयमाणस्तु यं यं पश्यति चक्षुषा पदा वा संस्पृशेत् सद्यः साधु असात् स विमुच्यते न कुतश्चित् भयं तस्य विद्यां धारयतः भवेत् राजदस्यु ग्रहादिभ्यः व्याघ्रादिभ्यः च कर्हिचित् इमां विद्यां पुरा कश्चित् कौशिकः धारयन् द्विजः योगधारणया स्वाङ्गं जहौ स मरुधन्वनि तस्य उपरि विमानेन गन्धर्वपतिः एकदा ययौ चित्ररथः स्त्रीभिः वृतः यत्र द्विजक्षयः गगनात् अन्यपतत् सद्यः स विमानः हि अवाक्षिराः स बालखिल्यवचनाद् अस्थीनि आदाय विस्मितः प्रास्य प्राची सरस्वत्यां स्नात्वा धाम स्वमन्वगात् श्रीशुक उवाच य इदं शृणुयात् काले यः धारयति च आदृतः तं नमस्यन्ति भूतानि मुच्यते सर्वतः भयात् एतां विद्याम् अधिगतः विश्वरूपात् शतक्रतुः त्रैलोक्यलक्ष्मीं बुभुजे विनिर्जित्य मृधे असुरान् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां षष्ठस्कन्धे नारायणावर्मकथनं नाम अष्टमोऽध्यायः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।
श्रीमद्भागवते षष्ठस्कन्धे अष्टमोऽध्यायः। राजोवाच यया गुप्तः सहस्राक्षः सवाहान् रिपुसैनिकान् क्रीडन्निव विनिर्जित्य त्रिलोक्या बुभुजे श्रियं भगवंस्तन्ममाख्याहि वर्मनारायणात्मकं यथा ततायिनः शत्रून् येन गुप्तो जयन्मृधे। श्रीशुक उवाच वृतः पुरोहितस्त्वाष्ट्रो महेन्द्रायानुपृच्छते नारायणाख्यं वर्माः तदिहैकमनाः शृणु। विश्वरूप उवाच धौताङ्घ्रिपाणिराचम्य स पवित्र उदङ्मुखः कृतस्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचिः नारायणमयं वर्म सन्नह्येद् भय आगते पादयोर्जानुनोरूर्वोरुदरे हृद्यथोरसि मुखे शिरस्यानुपूर्व्यादोङ्कारादीनि विन्यसेत्। ॐ नमो नारायणायेति विपर्ययमथापि वा करन्यासं ततः कुर्याद् द्वादशाक्षरविद्यया प्रणवादियकारान्तमङ्गुल्यं मङ्गुष्ठपर्वसु न्यसेद्धृदयम् ओङ्कारं विकारमनुमूर्धनि षकारं तु भ्रुवोर्मध्ये णकारं शिखया दिशेत् वेकारं नेत्रयोर्युञ्ज्यान्नकारं सर्वसन्धृषु मकारमस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधः सविसर्गं फडन्तं तत् सर्वदिक्षु विनिर्दिशेत्। ॐ विष्णवे नम इति आत्मानं परमं ध्यायेद् ध्येयं षट्शक्तिभिर्युतं विद्यातेजस्तपोमूर्तिमिमं मन्त्रमुदाहरेत्। ॐ हरिर्विदध्यान् मम सर्वरक्षां न्यस्ताङ्घ्रिपद्मः पतगेन्द्रपृष्ठे दरारिचर्मासि गदेषु च पपाशान् दधानोऽष्टगुणोऽष्टबाहुः जलेषु मां रक्षतु मत्स्यमूर्तिर्यादो गणेभ्यो वरुणस्य पाशात् स्थलेषु मायावटुवामनो व्यात् त्रिविक्रमख्येवतु विश्वरूपः दुर्गेष्वटव्याजिमुखादिषु प्रभुः पायाण्ड्रसिंहो सुरयूथपारिः विमुञ्चतो यस्य महाट्टहासं दिशो विनेदुर्न्यपतंश्च गर्भाः रक्षत्वसौमाध्वनियज्ञकल्पः स्वधं श्रयोन्नीतधरो वराहः रामोद्रिकूटेष्वथ विप्रवासे स लक्ष्मणो व्याद्भरताग्रजोऽस्मान् मामुग्रधर्मादखिलात् प्रमादात् नारायणः पातु नरश्च हासात् दत्तस्त्वयोगादथ योगनाथः पायाद्गुणेशः कपिलः कर्मबन्धात् सनत्कुमारोऽवतु कामदेवाधयः शीर्षा मां पथि देवहेळनात् देवर्षिवर्यः पुरुषार्चनान्तरात् कूर्मो हरिर्मां निरयादशेषात् धन्वन्तरिर्भगवान् पात्वपथ्याद् द्वन्द्वाद्भयादृषभो निर्जितात्मा यज्ञश्च लोकादवताज्जनान्ताद् बलो गणात् क्रोधवशादहीन्द्रः द्वैपायनो भगवानप्रबोधात् बुद्धस्तु पाखण्डगणात् प्रमादात् कल्किक्कले कालमलात् प्रपातु धर्मावनायोरुकृतावतारः मां केशवो गदया प्रातरव्याद् गोविन्द आसङ्गवमात्तवेणुः नारायणः प्राह्न उदात्तशक्तिः मध्यन्दिने विष्णुररीन्द्रपाणिः देवोपराह्ने मधुहोग्रधन्वा
सायं त्रिधामावतु माधवो मां दोषे हृषीकेश उतार्धरात्रे निशीथये कोऽवतु पद्मनाभः श्रीवत्सधामा पररात्र ईशः प्रत्यूष ईशोऽसि धरो जनार्दनः दामोदरो व्यादनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तानलतिग्मनेमि भ्रमत्समन्ताद्भगवत्प्रयुक्तं दन्दग्धिदन्दग्ध्यरिसैन्यमाशु कक्षं यथा वातसखो हुताशः गदेशनिस्पर्शनविस्फुलिङ्गे निष्पिण्ढ्यजितप्रियासि कूष्माण्डवैनायकयक्षरक्षो भूतग्रहांश्चूर्णय चूर्णयादीन् त्वं यातु धानप्रमथप्रेम मातृपिशाच विप्रग्रहघोरदृष्टीन् दरेन्द्रविद्रावय कृष्णपूरितो भीमस्वनोरेर्हृदयानि कम्पयन् त्वं तिग्मधारासि वरारिसैन्यं ईशप्रयुक्तो मम छिन्धि चक्षूंषि चर्मश्छतचन्द्रछादय दृशामघोनां हरपापचक्षुषां यन्नो भयं गृहेभ्योऽभूत् कुतेभ्यो नृभ्य एव च सरीसृपेभ्यो दंशिभ्यो भूतेभ्योऽम्होभ्य एव वा सर्वाण्येतानि भगवन्नामरूपास्त्रकीर्तनात् प्रयान्तु संशयं सद्यो येन श्रेयः प्रतीपकाः गरुडो भगवान् स्तोत्रस्तोभश्छन्दोमयः प्रभुः रक्षत्वशेषकृच्छ्रेभ्यो विश्वक्सेनस्वनामभिः सर्वापद्भ्यो हरेर्नामरूपयानायुधानिनः बुद्धीन्द्रियमनःप्राणान् पान्तु पार्षदभूषणाः यथा हि भगवानेव वस्तुतः सदसच्चयत् सत्येनानेन नः सर्वे यान्तु नाशमुपद्रवाः यथैकात्म्यानुभावानां विकल्परहितस्वयं भूषणायुधलिङ्गाख्य धत्ते शक्ति स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वैः स्वरूपैः नः सदा सर्वत्र सर्वगः विदिक्षु दिक्षूर्ध्वमधः समन्तात् अन्तर्बहिर्भगवान् नारसिंहः प्रहापयन् लोकभयं स्वनेन स्वतेजसाग्रस्तसमस्ततेजाः मघवन्निदमाख्यातं वर्म नारायणात्मकं विजेष्यस्यञ्जसा येन दंशितोऽसुरयूथपान् एतद्धारयमाणस्तु यं यं पश्यति चक्षुषा पदा वा संस्पृशेत् सद्यः साध्वसात् स विमुच्यते न कुतश्चिद्भयं तस्य विद्यां धारयतो भवेत् राजदस्युग्रहादिभ्यो व्याघ्रादिभ्यश्च कर्हिचित् इमां विद्यां पुरां कश्चित् कौशिको धारयन् द्विजः योगधारणया स्वाङ्गं जहौसमरुधन्वनि तस्योपरि विमानेन गन्धर्वपतिरेकदा ययौ चित्ररथस्त्रीभिर्वृतो यत्र द्विजक्षयः गगनान्यपतत्सद्यः स विमानो ह्यवाक्षिराः सबालखिल्या वचनाद् अस्तीन्यादाय विस्मितः प्रास्य प्राची सरस्वत्यां स्नात्वा धामस्वमन्वगात् श्रीशुक उवाच यैदं शृणुयात् काले यो धारयति चादृतः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यामधिगतो विश्वरूपाच्छतक्रतुः त्रैलोक्यलक्ष्मीं बुभुजे विनिर्जित्य मृधे सुरान् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां षष्ठस्कन्धे नारायणवर्मकथनं नाम अष्टमोऽध्यायः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।